ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Srimannarayaneeyam Dashakam 12 Shloka 5. कः असौ अचिन्त्य, कः असौ अचिन्त्य, कोऽसावचिन्त्य, कोऽसावचिन्त्य, महिमा, महिमा, कोऽसावचिन्त्य महिमा, कोऽसावचिन्त्य महिमा, किटिः उत्थितः, किटिः उत्थितः, किटिरुत्थितः, किटिरुत्थितः, मे, मे, किटिरुत्थितः मे, किटिरुत्थितः मे, किटिरुत्थितो मे, किटिरुत्थितो मे, कोऽसावचिन्त्य महिमा, कोऽसावचिन्त्य महिमा, किटिरुत्थितो मे, किटिरुत्थितो मे, कोऽसावचिन्त्य महिमा, किटिरुत्थितो मे, कोऽसावचिन्त्य महिमा, किटिरुत्थितो मे। नासापुटात् किमु, नासापुटात् किमु, भवेत् अजितस्य, भवेत् अजितस्य, भवेदजितस्य, भवेदजितस्य, माया, माया। नासापुटात् किमु, नासापुटात् किमु, भवेदजितस्य माया, भवेदजितस्य माया, नासापुटात् किमु भवेदजितस्य माया, नासापुटात् किमु भवेदजितस्य माया। कोऽसावाचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया, कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं, इत्थं, विचिन्तयति, विचिन्तयति, धातरि, धातरि, शैलमात्रः, शैलमात्रः, इत्थं विचिन्तयति, इत्थं विचिन्तयति, धातरि शैलमात्रः, धातरि शैलमात्रः, इत्थं विचिन्तयति धातरि शैलमात्रः, इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यः भवन्, सद्यः भवन्, सद्यो भवन्, सद्यो भवन्, किल, किल, सद्यो भवन् किल, सद्यो भवन् किल, जगर्जिथ घोरघोरं, जगर्जिथ घोरघोरं, सद्यो भवन् किल, सद्यो भवन् किल, जगर्जिथ घोरघोरं, जगर्जिथ घोरघोरं, सद्यो भवन् किल, जगर्जिथ घोरघोरं, सद्यो भवन् किल, जगर्जिथ घोरघोरम्। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। कोऽसावाचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया, कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्रः, सद्यो भवन् किल जगर्जिथ घोरघोरम्। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे, नासापुटात् किमु भवेदजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम्।